भविष्य पुराणम भ्राम पर्व द्वात्रिंशोऽध्याय पंचमी कल्पे नागाना मातृदत्त शाप कारणं वर्णयित्वा आस्तिकेन तद्दुःख निवारणं कृतमिति तज्जन्मदिनं पंचमी नागानामानन्दकरीति नागपंचमी व्रतवर्णनं सुमन्तुरुवाच पंचमी दयिता राजन् नागानां नन्दीवर्धिनी पंचम्यां किल नागानां भवतीत्युत्सवो महान् वासुकेस्तक्षकश्चैव कालियो मणिभद्रकः ऐरावतो धृतराष्ट्रः कर्कोटकधनञ्जयो एते प्रयच्छन्त्यभयं प्राणिनां प्राणजीविता पञ्चम्यां स्नपयन्तीह नागान् क्षीरेण ये नराः तेषां कुले प्रयच्छन्ति ते भयप्राणदक्षिणां शप्ता नागा यदा मात्रा दह्यमाना दिवानिशं निर्वापयन्ति स्नपनैर्गवां क्षीरेण मिश्रितैः ये स्नपयन्ति वै नागान् भक्त्या श्रद्धा समन्विता तेषां कुले सर्पभयं न भवेद् इति निश्चयः शतानीक उवाच मात्रा शप्ता कथं नागाः किं समुद्दिश्य कारणं कथं चानन्दकरणं कस्य वा सम्प्रसादजम् सुमन्तुरुवाच उच्चैश्रवा अश्वरत्नं श्वेतो जातो मृतोद्भवः तं दृष्ट्वा ताब्रवीत्कद्रोन् नागानां जननी स्वसाम् अश्वरत्नम् इदं श्वेतं सम्प्रेक्षे मृतसम्भवम् कृष्णांश्च वीक्षसे बालान् सर्वं श्वेतमुताम्बरे विनतो वाच सर्वश्वेतो हयवरो नास्य कृष्णो न लोहितः कथं पश्यसि कृष्णं त्वं विनतो वाच तां स्वसां कद्रुरुवाच वीक्षेऽहमेकनयना कृष्णबालसमन्वितं द्विनेत्रा त्वं तु विनते न पश्यसि पणं कुरु विनतो वाच अहं दासी भवित्री ते कृष्णे केशे प्रदर्शिते न चेद्दर्शयसे कद्रो मम दासी भविष्यसि एवं ते विपणं कृत्वा गते क्रोध समन्विते विनता शयने सुप्ता कद्रोर्जिह्ममचिन्तयत् आहूय पुत्रान् प्रोवाच बाला भूत्वा हयोत्तमे तिष्ठध्वं विपणे जेष्ये विनतां जयगर्धिनीं प्रोच्युस्त
ते जिह्म बुद्धिं तां नागामातां विगृह्यत अधर्म्यमे तन्मातस्ते न करिष्याम ते वचः तान् शशाप रुषकद्रुः पावको वप्रदक्ष्यति गते बहुत्तिते काले पांडवो जनमे जयः सर्पसत्रं सकर्ता वै भुवि ह्यन्ये सुदुष्करम् तस्मिन् सत्रे स निग्मांशुः पावको वप्रदक्ष्यति एवं शप्त्वा रुषाकद्रुः किञ्चिन्नोक्तवती तु सा मात्रा शप्तास्तथा नागाः कर्तव्यं नान्वपत्सत वासुकिं दुःखितं ज्ञात्वा ब्रह्मा प्रोवाच सान्त्वयन् मा शुच वासुकेत्यर्थं शृणो मद्वचनपरम् यावरकुले जातो चरत्कारोरिति द्विजः भविष्यति महातेजास्तस्मिन् काले तपोनिधिः भगिनीं च जरत्कारुं तस्मै त्वं प्रतिदास्यसि भविता तस्य पुत्रो सा वास्तिक इति विश्रुतः सत्तत्सत्रं प्रवृद्धं वै नागानां भयदं महत् निषेधेत् सुमतिर्वाग्भिर् अग्र्याभिस्तं न विष्यति तदीमां भगिनीं राजन्स्तस्य त्वं प्रतिदास्यसि जरत्कारुं जरत्कारोः प्रदद्या अविचारयन् यदा सो प्रार्थते रण्ये यत्किञ्चिद्देवदिष्यति तत्कर्तव्यम् अशङ्केन यदि चे श्रेय आत्मनः पितामहवच श्रुत्वा वासुकी प्रणिपत्य च तत्करोत् यथा चोक्तं यत्नं च परमास्थितः तच्छ्रुत्वा पन्नगा सर्वे प्रहर्षोत्फुल्लोचनाः पुनर्जातं मिवात्मानं मेनिरे भुजगोत्तमाः तत्र सत्रं महाबाहो तव पित्रा प्रवर्तितं ऋद्विग्भिः सहितेनेह सर्वलोकेषु दुष्करम् प्रोक्तं च विष्णुना पूर्वं धर्मपुत्रस्य धीमतः अवश्यं तस्य भविता नागानां भयकारकम् तस्मात् कालान्तराद् राजन् साग्रे वर्षशते गते तत्सत्रं भविता घोरम् नागानां क्षयकारकम् यास्यन्त्यधर्मभरिता दन्तशोका विशोल्बणाः कोटिसङ्ख्या महाराज निपतिष्यन्त्यहर्निशम् अपूर्वे तु निमग्नानां घोरे रौद्राग्निसागरे आस्तिकस्तत्र भविता तेषां नौर्वह्निसाहरे श्रुत्वा स चाग्निं राजानं
ऋत्विजस्तदनन्तरम् निर्वर्तयिष्यते यागम् नागानामोहनम् परम्। पञ्चम्यां तत्र भविता ब्रह्मा प्रोवाच लेलिहान् तस्मादियं महाबाहो पञ्चमी दयिता सदा नागानाम् आनन्दकरी दत्ता वै ब्रह्मणा पुरा। कृत्वा तु भोजनं पूर्वं ब्रह्मणानां तु कामतः कृत्वा तु भोजनं पूर्वं ब्राह्मणानां तु कामतः विसृज्य नागा प्रियन्तां ये केचित् पृथिवीतले। ये च हेलिमरीचिस्था एन्तरे दिवि संस्थिताः ये नदीषु महानागा ये सरस्वतीगामिनः ये च वापि तडागेषु तेषु सर्वेषु वै नमः। नागान् विप्रांश्च सम्पूज्य विसृज्य च यथार्थतः ततपश्चात्तु भुञ्जीत सह भृत्यैर्नराधिप पूर्वं मधुरमश्नीयात् ततो भुञ्जीत कामतः। एवं नियमयुक्तस्य यत्फलं तन्ने बोधमे मृतो नागपुरं याति पूज्यमानोऽप्सरोगणैः विमानवरमारूढो रमते कालमीप्सितम्। इह चागत्य राजा सा वयुतानां वरो भवेत् सर्वरत्नसमृद्धः स्यात् वाहनाढ्यश्च जायते। पञ्चजन्मान्यसो राजा द्वापरे द्वापरे भवेत् आधिव्याधिविनिर्मुक्तः पत्नीपुत्रसहायवान्। तस्मात् पूज्याश्च पाल्याश्च घृतपायसगुग्गुलैः। शतानि कवच दशन्ति ये नरं विप्र नागाक्रोधसमन्विताः भवेत् किं तस्य दष्टस्य विस्तराद् ब्रूहि मे द्विज। सुमन्तुरुवच नागदष्टो नरो राजन् प्राप्य मृत्युं व्रजत्यदः अधोगत्या भवेत् सर्पो निर्विशो नात्र संशयः। शतानि कवच नागदष्ट पिता यस्य भ्राता वा दुहितापि वा माता पुत्रोऽथ वा भार्या किं कर्तव्यं वदस्व मे। मोक्षाय तस्य विप्रेन्द्र दानं व्रतमुपोषणं ब्रूहि तद्दिवज शार्दूल येन तद्वै करोम्यहम्। ब्रूहि तद्विज शार्दूल येन तद्वै करोम्यहम्। सुमन्तुरुवाच उपोष्या पञ्चमी राजन् नागानां पुष्टिवर्धिनी त्वमेवम् एकं राजेन्द्र विधानं शृणु भारत। मासि भाद्रपदे यातु कृष्णपक्षे महीपते
महापुण्या तु सा प्रोक्ता ग्राह्यापि च महीपते। ज्ञेया द्वादश पञ्चम्यो हायने भरतर्षभ चतुर्थ्यां त्वेकभक्तं तु तस्यां नक्तं प्रकीर्तितम्। भुवि चित्रमयान्नागान्नथ वा खलधूतकान् कृत्वा दारो मयान् वापि अथ वा मृण्मयान् नृप। पञ्चम्याम् अर्चयेद्भक्त्या नागानां पञ्चकं नृप करवीरैशतपत्रैर् जाति पुष्पैश्च सुव्रत तथा गंधैश्च धूपैश्च पूज्य पञ्चकमुत्तमम्। ब्राह्मणं भोजयेत् पश्चात् घृतपायस मोदकैः। अनन्तो वासुकी शङ्कः पद्मकम्बल एव च तथा कर्कोटको नागो नागो ह्यश्वत्तरो नृप। धृतराष्ट्रशङ्कपालः कालीयस्तक्षकस्तथा पिङ्गलश्च तथा नागो मासि मासि प्रकीर्तिताः। वत्सरान्ते पारणं स्याद् ब्राह्मणान् भोजयेद् बहून् इतिहासविदेनागं गौरिकेन कृतं नृप। इतिहासविदेनाहं गैरिकेण कृतं नृप तथार्चना प्रदातव्या वाचकाय महीपते। एष वै नागपञ्चम्या विधि प्रोक्ता बुधैर्नृप। तव पित्राकृतश्चैव पितुर्मोक्षाय भारत। त्वमेकमेकं वैवीर पञ्चम्यां भरतर्षभ सुवर्णभारनिष्पन्नं नागं दत्त्वा तथा च गां व्यासाय कुरु शार्दूल पितुरान्नृण्यमाप्नुयाः। तव पित्रा कृता ह्येवं पञ्चम्योपासनानृप। उत्सृज्य नागतं वीर तव पूर्वपितामहः पुष्पोत्तरं सदो गत्वा तथा पुष्पसदो नृप। सुनासीरसदो गत्वा तदा भर्गः सदो गतः। स्वभूसदस्ततो गत्वा कञ्जजस्य सदो गतः। अन्येऽपि ये करिष्यन्ति इदं व्रतमनुत्तमं दष्टको मोक्ष्यते तेषां शुभं स्थानमवाप्स्यति। यश्चेदं शृणोयान्नित्यं नरश्रद्धा समन्वितः कुले तस्य न नागेभ्यो भयं भवति कुत्रचित्। कुले तस्य न नागेभ्यो भयं भवति कुत्रचित्। इति श्रीभविष्ये महापुराणे शतार्धसहस्र्यां संहितायां ब्राह्मे पर्वणि पञ्चमी कल्पे नागपञ्चमी व्रतवर्णनं नाम द्वात्रिंशोऽध्यायः।